ॐ श्री गणेशाय नमः। श्री हनुमते नमः। श्री हनुमत् पंचरत्नस्तोत्रम्। ॐ सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम्। वं विश्वरूपं हसितं गर्जितं मेघक्षत्रं। तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं। कं कन्दर्पवस्यं कमलमनहरं साकिनीकालरूपम्। रं रामदूतं रणगजदमितं रावणच्छेददक्षम्। बं बालरूपं नतगिरिचरणं कंपितं सूर्यबिम्बम्। मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनाम्। हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम्। दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम्। ॐ उच्चाटितं वै सकलभुवतलं योगिनी वृन्दरूपम्। क्षं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम्। क्षें क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम्। कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे। दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम्। ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते। देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम्। त्वं वेदतत्त्वं बहुरिच यजुषं शामचार्थस्वरूपम्। कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान्। खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम्। ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम्। संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे। राजद्वारे च मार्गे गिरिगुहविवरे चोसरे कन्दरे वा। भूतप्रेतादियुक्ते ग्रहगणविषये साकिनी डाकिनीनाम्। देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम्। ॐ सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम्। वं विश्वरूपं हसितं गर्जितं मेघक्षत्रं। तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं। कं कन्दर्पवस्यं कमलमनहरं साकिनीकालरूपम्। रं रामदूतं रणगजदमितं रावणच्छेददक्षम्। बं बालरूपं नतगिरिचरणं कं
कम्पितं सूर्यबिम्बम् मम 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगिनी वृन्दरूपम् क्षं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्ष दुर्गम् क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेद तत्त्वं बहुरिच यजुषं श्यामचार्थस्वरूपम् कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोसरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये साकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडनेनाशकस्त्वम् ॐ सं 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 सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं हह हह हसितं गर्जितं मेघक्षत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं साकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बम् मम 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगिनी वृन्दरूपम् क्षं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्ष दुर्गम् क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे
दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेद तत्त्वं बहुरिच यजुषं सामचार्थस्वरूपम् कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोसरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये साकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडनेनाशकस्त्वम् ॐ सं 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 सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम् वं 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 विश्वरूपं हः हः हसितं गर्जितं मेघक्षत्रम् तं तं त्रैलोक्यनाथं तपतिदिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं साकिनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनाम् हुं हुं हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगिनी वृन्दरूपम् क्षं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मोच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेद तत्त्वं बहुरिच यजुषं सामचार्थस्वरूपम् कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये
जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोसरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये साकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडनेनाशकस्त्वम् ॐ सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हसितं गर्जितं मेघक्षत्रं तं त्रैलोक्यनाथं तपतिदिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवस्यं कमलमनहरं साकिनीकालरूपं रं रामदूतं रणगजदमितं रावणच्छेददक्षं बं बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यं दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगिनी वृन्दरूपं क्षं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् क्षें क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं ह्रां ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं वेदतत्त्वं बहुरिच यजुषं श्यामचार्थस्वरूपं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोसरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये साकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडनेनाशकस्त्वम्